विष्णु वसनकारो भूतभव्य भवत्प्रभु भूतकृद्भूतविर्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मोक्षाणां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवस्थाणुर्भूतानिर्निरव्ययः सम्भवो भावयो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महाश्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मधुस्कश्च स्थाविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रकर्दनः प्रभूतस्त्रीकाकुलधाम पवित्रं मङ्गलं परम् ईशानः प्राणतः प्राणो ज्येष्ठश्रेष्ठः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमीरन्वे मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः प्रीतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः आहा संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अधः सर्वेश्वरः सिद्धः सिद्धे सर्वादिरच्युतः वृषाकाभिरमेयात्मा सर्वयोगाविनिश्रितः वासुर्वासो मनः सत्य समात्मा संहितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बाहु शिराभ्रुर्विश्वयोनिषु चिश्रवः अमृतः शाश्वतः स्थाणुर्वरारो महातपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो वेदाविदाव्यांगो वेदांगो वेदविद्करिः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः पिताकृतः चतुरात्मा चतुर्व्यूहाश्चतुर्दंशः चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाभिजः अनागो विजयो जेतः विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः रामोघसुचिरोर्जितः आदिन्द्रः शङ्करः सर्गो धृतात्मा नियमो यमः वैरो वैद्यः सदा योगी वीरः माधवो मनुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महागतिः अनिर्देश्य वपुः श्रीमानोमि आत्मा महाकृतिः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः।